हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुंच प्रणमामि पुनः पुनः। उपस्थिताः समेऽपि श्रोतारः कस्य गणस्य संयोजकाः। गत सप्ताहे किंचित कारणवशात् पाठस्य व्यवधानं जातम्। अहम् एकं निवेदनं करोमि, सूचयामि च यत् यदि एवं विधस्य व्यवधानं पुनः आगमिष्यति चेत् अस्मिन् गणे अहं पाठं नैव पाठयिष्यामि। यदि पुनः तदेव कारणम् आगमिष्यति यत् कारणं गत सप्ताहे आसीत्। यदि तादृशमेव कारणं पुनः आगमिष्यति चेत् अहं स्वसम्पर्कमाध्यमेन वाक्यपदीयस्य ब्रह्मकाण्डस्य व्याख्यानं सम्पूर्तिं करिष्यामि। एतद्गणमाध्यमेन अहं नैव पाठयिष्यामि। अतः पुनः तादृशी असावधानता न भवितव्या। यादृशी असावधानता गत सप्ताहे जाता भवतु। अतएव अहं स्वस्मिन् फेसबुक गणे एका सूचनापि दत्ता। तस्मिन्नेव दिने गत सप्ताहे रविवासरे एव सूचना दत्ता यत् यदि अस्य साक्षात् प्रसारणस्य यः माध्यमः अस्ति तस्य माध्यमस्य यदि पिधानं भविष्यति चेत् अहं स्व साक्षात् प्रसारणमाध्यमेन वाक्यपदीय अवशिष्टस्य वाक्यपदीयस्य व्याख्यानं करिष्यामि। धन्यवादाः। इदानीं विषयः प्रचलति यद् शब्दे शक्तिद्वयं वर्तते। एका शक्तिः ग्राह्यत्व शक्तिः, अपरा च ग्राहकत्व शक्तिः। ग्राह्यत्वं ग्राहकत्वं शक्तिद्वयं विद्यते शब्दे। तत्र शास्त्रीयं प्रमाणं प्रदर्शितम्। एतद् विषये शास्त्रीयं प्रमाणं प्रदर्शितम्। इदानीं लौकिकानुभवं प्रमाणं प्रदर्शयति। लौकिकानुभवं प्रमाणत्वेन उपन्यस्यति आचार्यः यद् निश्चप्रचमेव शब्दे शक्तिद्वयं स्वीकर्तव्यम्। ग्राहकत्वमपि स्वीकर्तव्यम्, ग्राह्यत्वमपि स्वीकर्तव्यम्। ग्राह्यत्वम् अर्थात् ज्ञान विषयत्वम्, ग्राहकत्वम् अर्थात् ज्ञानजनकत्वम्। अतः शब्दे ज्ञानजनकत्वमपि विद्यते, शब्दे ज्ञानविषयत्वमपि विद्यते। एवं रीत्या शक्तिद्वयम् अवश्यमेव स्वीकर्तव्यं शब्दे। एतद् विषये लौकिकानुभवं प्रमाणत्वेन उपन्यस्यति आचार्यः भर्तृहरिः। तदेव कथयति यत् विषयत्वम् अनापन्नैः शब्दैः नार्थः प्रतीयते, न सत्ययैव तेऽर्थानाम् अग्रहीताः प्रकाशकाः। विषयत् अन्वयः वर्तते अस्य पद्यस्य यद् विषयत्वम् अनापन्नैः शब्दैः अर्थः न गम्यते, न प्रतीयते, ते अनुगृहीताः, ते अग्रहीताः सत्तया एव अर्थानां न प्रकाशकाः। विषयत्वम् अर्थात स्वयं ज्ञान विषयत्वम्। यदि शब्दः स्वयं ज्ञान विषयत्वं न प्राप्नोति, अनापन्नः अप्राप्तैः, अनापन्नः अप्राप्तः,
अनापन्नैः अप्राप्तैः, अनापन्नः अप्राप्तः। तो शब्दः यदि स्वयं ज्ञान विषयत्वं न प्राप्नोति तदा तेन शब्देन या तैः शब्दैः अर्थः न प्रतीयते, अर्थः न बोध्यते। अर्थः जाति व्यक्त्यादिः कश्चनपि अविधेयः न प्रतीयते, बोध विषयो न भवति। तत्र कारणं किमस्ति? इदानीं कारणं प्रतिपादयति। यद ते शब्दाः अनुगृहीताः अज्ञाताः अनवधृतस्वरूपाः, अज्ञाताः अनवधृतस्वरूपाः सत्तया अनुच्चारिताः हृदये सत्तामात्रेण देशान्तरे वा उच्चारितः तत्र स्थितिमात्रेण स्वाविधेयानां न प्रकाशकाः न बोधकाः, किन्तु शब्दः स्वयं सम्यक् ज्ञाता एव शब्दाः अर्थबोधकाः भवन्तीति अनुभवः। उच्चैरुदात्तः इत्यस्मिन् सूत्रेपि भगवता भाष्यकारेण उक्तम् उच्चरितः एव शब्दः प्रत्यायकः नानुच्चारितः। यह शब्दः उच्चारितः वर्तते, उच्चारितः अर्थात श्रवणेन्द्रियजन्य ज्ञान विषयः। यह यस्य शब्दस्य यस्मिन् शब्दे उच्चरितत्वं विद्यते सः शब्दः एव श्रवणेन्द्रियजन्य ज्ञान विषयः। उच्चारित पदेन स्वीकर्तव्यं श्रवणेन्द्रियजन्य ज्ञान विषयः। तो यह शब्दः श्रोतुः श्रवणेन्द्रियजन्य ज्ञान विषयः भवति। यह शब्दः श्रोता शृणु यं शब्दं श्रोता शृणोति तेनैव शब्देन श्रोता अर्थं जानाति, तेनैव शब्देन श्रोता अर्थं श्रोत्रा अर्थं बुध्यते। यतोहि चिन्तयन्तु विचारयन्तु यद् कश्चन जनः प्रयागराजे विद्यते, कश्चन च जनः काश्यां विद्यते। प्रयागराजे यः कश्चन जनः विद्यते सः शब्दम् उच्चारयति, किन्तु काशीस्थः यः जनः सः जनः तं शब्दं न शृणोति यं शब्दम् उच्चारितवान् प्रयागस्थः प्रयागराजस्थः जनः। अतः प्रयागराजस्थेन जनेन उच्चारितेन शब्देन काशीस्थः यः जनः सः जनः तेन शब्देन या तस्य जनस्य तेन शब्देन अर्थावबोधो न भवति। कारणं किमस्ति? कारणमिदमेव यद् दूरत्वदोषवशात् प्रयागस्थेन जनेन उच्चारितः यः शब्दः सः शब्दः काशीस्थ जनेन श्रवणेन्द्रियजन्य ज्ञान विषयो न जातः। काशीस्थः यः जनः तस्य श्रवणेन्द्रियजन्य ज्ञान विषयो न जातः। एतदेव कारणं यद् शब्दः उच्चरितः एव प्रत्यायकः श्रोतुः कृते अथवा श्रोता यं शब्दं शृणोति तेनैव शब्देन अर्थं जानाति, अर्थः बुध्यते वा। एवं सति यदि शब्दः स्वयं ज्ञान विषयो न भविष्यति चेत तदा कथं शब्दः यदि स्वयं ज्ञान विषयः न भविष्यति चेत तदा कथं ज्ञानजनकः भविष्यति। अतः अवश्यमेव शब्दे ज्ञानजनकत्वं तु अस्त्येव, किन्तु ज्ञान विषयत्वमपि वर्तते। अपि च इदमपि एकं कारणं विचारणीयं यद् शब्दनिष्ठापि शक्तिः अर्थबोधनिष्ठ जन्यता निरूपिता जनकता शब्दनिष्ठा वर्तते।
बह्नौ अपि दाहकता शक्ति विद्यते, किंतु बह्नौ या दाहकता शक्ति सा स्वरूप सती कारणता अस्ति तत्र, किंतु शब्दे या बोधजनकता सा स्वरूप सती कारणं नास्ति। तस्यां शक्तौ स्वरूप सती कारणता नास्ति, किंतु ज्ञाता सती कारणता वर्तते इति भेदः वर्तते। अतएव उक्तं सत्तयैव तेऽर्थानाम् अग्रहीतः प्रकाशकाः न सत्तया एव। अस्मन् मते शब्दः नित्यः। यः यदवस्तु नित्यं भवति, यदवस्तु सर्वदा नित्यत्वं भजति, तस्य वस्तुनः सत्तायाः या तस्य वस्तुनः अभावः कदापि न भवति। तदवस्तु तद्द्रव्यं सह पदार्थः सर्वदा विद्यते, सर्वस्मिन् काले विद्यते। यदवस्तु नित्यत्वम् अनुभवति, तदवस्तु देश काल परिच्छेदातीतः भवति, देश काल परिच्छेदातीतत्वं भजति। अर्थात न हि देशेन अवच्छिन्नः भवति, न हि केनचित् कालेन अवच्छिन्नो भवति। देश काल परिच्छेदातीतः, तद्देशावच्छेदेन तत्कालावच्छेदेन वा तस्य वस्तुनः ग्रहणं न कर्तुं शक्नुमः, किन्तु तदवस्तु सर्वत्र विद्यते। यदस्ति नित्यं, यदवस्तु नित्यमस्ति, नित्यत्वं भजति, तत्तु सर्वदा कालत्रये सर्वस्मिन् देशे विद्यते। अस्मन् मते शब्दः नित्यः। अतः उत्पत्तेः प्रागपि तस्य सत्ता, अभिव्यक्तेः विनाशानन्तरमपि तस्य सत्ता। अभिव्यक्तेः प्रागपि तस्य सत्ता, अथ च अभिव्यक्तिनाशानन्तरमपि तस्य सत्ता। शब्दस्तु विद्यते, किंतु विद्यमानोऽपि शब्दः सदा सर्वदा अर्थं नोपस्थापयति, सदा सर्वदा अर्थं न जनयति, न बोधयति। कारणमिदमेव यद् पूर्वं तच्छब्दनिष्ठा या शक्तिः, तस्याः शक्तेः ज्ञानानन्तरमेव अर्थस्य बोधः भवति। अथ च श्रोता यदा वक्त्रा उच्चारितं शब्दं शृणोति, तदा एव तत्शब्दजन्य ज्ञान विषयो भवति। अतएव उक्तम् उच्चरितः एव प्रत्यायकः नानुच्चारितः इति। अतः अनुभव बलात् शब्दे ग्राह्यत्वमपि वर्तते, ग्राहकत्वमपि वर्तते। इदानीम् अस्याः कारिकायाः यदि विमर्शरूपेण कश्चन सारांशः उच्यते चेत् तदा अयमेव सारांशः भवितुमर्हति यद् शब्दस्य चतुर्विधा हि वाक् परा पश्यन्ति मध्यमा वैखरी इति भेदात्। तत्र वक्तुः हृदये सूक्ष्मरूपेण वर्तमानः यः शब्दः अनुच्चारणदशायां विद्यते। अनुच्चारणदशायां शब्दस्य अधिकरणं किम्? यदि शब्दः नित्यः, नित्यस्य शब्दस्य अनुच्चारणदशायां किम् अधिकरणं? तदा सूक्ष्मरूपेण अनुच्चारणदशायां शब्दः सूक्ष्मरूपेण वक्तुहृदये विद्यते। अथवा देशान्तरे उच्चरितः सनपि शब्दः श्रोतृभिः श्रवणाभावदशायां सर्वथा अग्रहीत स्वरूपः भवति। कस्यापि वस्तुनः स्वरूपस्य ज्ञानं कदा न भवति। विचारणीयः अयमेव। कस्यापि वस्तुनः स्वरूपस्य वस्तुसत्त्वेपि
तस्य स्वरूपस्य ज्ञानं कदा न भवति। यदि एवं विचार्यते तदा अयमेव सिद्धान्तः फलति यद् उत्पत्तेः प्राक् अथवा अभिव्यक्तेः प्राक् तस्य स्वरूपस्य ज्ञानं न भवति, अथवा अनेकानि कारणानि विद्यन्ते यद् वस्तु सत्त्वेपि तस्य प्रत्यक्षात्मकं ज्ञानं न भवति, उपलब्धिः न भवति, अतिदूरात् अतिसामीप्यात् इत्यादि नाना कारणानि सन्ति। तेषु कारणेषु एकं कारणमस्ति दूरत्वमपि। वस्तु सत्ता अस्ति, वस्तु विद्यते, किन्तु दूरत्व दोषवशात् तस्य वस्तुनः उपलब्धि न भवति, ज्ञानं न भवति इति अवस्थाद्वये शब्दस्य स्वरूपस्य ज्ञानं न कर्तुं शक्नुमः। शब्दस्य अभिव्यक्तेः प्राक् शब्दस्य यद् स्वरूपं तस्य स्वरूपस्य ज्ञानं न भवति, अथवा अभिव्यक्त्यनन्तरमपि यदि देशान्तरे उच्चरितः शब्दः वर्तते, सः शब्दः देशान्तरे उच्चरितः अस्ति, तदानीन्तनकालेपि तस्य शब्दस्य श्रवणेन्द्रियजन्यज्ञानविषयत्वाभावात् स्वस्वरूपं न ज्ञापयति इति कारणद्वयम्। एवं सति अग्रहीत स्वरूपः कारणद्वयेन अग्रहीत स्वरूपः यः शब्दः सः शब्दः अर्थबोधको न भवति। सः एव शब्दः अर्थबोधकः भवति यस्य शब्दस्य स्वरूप ज्ञानं भवति। अतः एतस्मात् कारणात् अवश्यमेव इदं वक्तुं शक्नुमः यत् गृहीतः एव शब्दः अर्थबोधकः भवति। गृहीतः अर्थात् वर्तमानकालिक ज्ञानजन्य विषयः। गृहीतः इत्यत्र ज्ञानार्थग्रहधातोः वर्तमानकाले यक्ता प्रत्ययः, अतः वर्तमानकालिक ज्ञानविषयः गृहीतः वर्तमानकालिक ज्ञानविषयः, अग्रहीतः वर्तमानकालिक ज्ञानविषयाभावः। तो यह शब्दः वर्तमानकालिक ज्ञानविषयाभावः, श्रवणेन्द्रियजन्य ज्ञान वर्तमानकालिक श्रवणेन्द्रियजन्य ज्ञानविषयाभावः, सः शब्दः अर्थं न बोधयति नोपस्थापयति, किन्तु यह शब्दः वर्तमानकालिक श्रवणेन्द्रियजन्य ज्ञान विषयः वर्तते, सः शब्दः एव अर्थबोधकः भवति इति अनुभवः। एतद् अनुभवबलात् अवश्यमेव इदं स्वीकर्तव्यं यद् शब्दे यथा ज्ञानजनकत्वं वर्तते, ग्राहकत्वं वर्तते, तथैव ग्राह्यत्वमपि वर्तते इति। एवं रीत्या शक्तिद्वय संबलितम् उपपन्नं भवति शब्दे। कारणं तत्र शब्देन प्रथमं व्यावृतस्वरूपमेव गृह्यते। शब्देन प्रथमं व्यावृतस्वरूपम् अर्थात् तदनन्तरमेव अर्थस्य ज्ञानं। व्यावृतस्वरूपम् अर्थात् आन्पूर्व्याः एव पूर्वं ज्ञानं भवति, आन्पूर्व विशिष्टस्यैव श्रवणं भवति, अनन्तरमेव यदा तन्निष्ठशक्तिज्ञानस्य स्मरणं भवति, तन्निष्ठशक्तिज्ञानं जायते, तदा एव सः शब्दः अर्थबोधकः। यथा पूर्वमहमुक्तं यत् दाहं प्रतिबन्धिः स्वरूपसन कारणं वर्तते।
तस्य दाहकता शक्तिरपि स्वरूप सती कारणम बह्निः दाहं प्रति स्वरूपसन कारणम यतो हि यदा कश्चन जनः हस्तेन स्पृशति बह्निं तदा एव सः वह्निनिष्ठायाः उष्णतायाः अनुभवं करोति। तदा एव तस्य वह्निनिष्ठायाः उष्णतायाः ज्ञानं जायते। वह्निनिष्ठाया उष्णता तस्याः उष्णतायाः अनुभवः प्रत्यक्षात्मकः अनुभवः श्रवणेन न भवति। एवं न भवति यद् अहं गुड शब्दस्य उच्चारणं करोमि मुखे माधुर्यापत्तिः स्यात् एवं न भवति। किन्तु यदा कश्चन जनः बह्नौ हस्तं प्रक्षिपति हस्ते स्पर्शं करोति तदा एव बह्निनिष्ठाया दाहकता तस्याः दाहकतायाः तस्य अनुभवः। अतः स्वरूप सन एव बह्निः कारणम् अथ च दाहकतासक्तिरपि स्वरूप सती एव कारणम्। किन्तु शब्दस्तु अर्थबोधं प्रति ज्ञातः सन कारणं शब्दः स्वरूपः सन अर्थं प्रति अर्थज्ञानं प्रति कारणं न भवति। तो यथा शब्दः अर्थबोधं प्रति ज्ञातः सन कारणं भवति तथैव शब्दस्य शक्तिरपि ज्ञाता सत्येव कारणं न तो स्वरूप सत्ता मात्रेण। एवं रीत्या शब्दजन्य ज्ञानं प्रति शब्द ज्ञानं शब्द शक्ति ज्ञानं च उभयं कारणं। शब्दबोधं प्रति शब्द ज्ञानमपि कारणं शब्दनिष्ठ शक्ति ज्ञानमपि कारणम्। अतः गृहीतः एव शब्दः ग्राहकः इति कारिकायाः तात्पर्यम्। इदानीं द्वितीयं यत् पद्यं वर्तते तत् पद्यस्य इदं तात्पर्यं यद् सत्यमस्ति अनुभव कारणत्वं समानं शब्दे ग्राहकत्वं शब्दे च ग्राह्यत्वम् इदं सत्यमस्ति। किन्तु अस्ति कश्चन भेदः। स तु भेदः अयं वर्तते यद् इन्द्रियाणि अज्ञातानि सन्ति। अज्ञातैः इन्द्रियैः तत्सम्बन्धि विषयाणां ज्ञानं भवति। अज्ञातैः इन्द्रियैः तत्सम्बद्ध विषयाणां रसे रूपे च गंधे च शब्दे स्पर्शे अर्थात रूप रस गंध स्पर्श शब्द इत्यादि ये पंच विषयाः भवन्ति तत्तदिन्द्रियाणां। तत्र पंच विषयाणां प्रत्यक्षात्मकं ज्ञानं तत्तदिन्द्रियैः भवति। किन्तु इन्द्रियाणि अज्ञातानि सन्ति। शब्दस्तु ज्ञातः वर्तते। अतः दृष्टान्तं समानं नास्ति। दृष्टान्तः समानः नास्ति। दृष्टान्ते वैलक्षण्यं। ज्ञातः सन् शब्दः कारणम् अज्ञातानि इन्द्रियाणि कारणानि भवन्ति। एकत्र अज्ञातत्वं वर्तते एकत्र च ज्ञातत्वं वर्तते इति परस्पर विरोधः समानत्वं नास्ति। तदिदानीम् इति प्रश्नं मनसि निधाय इदानीम् उच्यते यद् अतो अनिर्ज्ञात रूपत्वात् किमाह इति अविधीयते नेन्द्रियाणां प्रकाशस्य अर्थे स्वरूपं गृह्यते यथा। अतः अनिर्ज्ञात रूपत्वात् किमाह इति अविधीयते इंद्रियाणां स्वरूपं प्रकाशस्य अर्थे यथा न गृह्यते। अर्थात प्राक अतो अनिर्ज्ञात रूपत्वात् किमाह इति अविधीयते
अतः अस्मात् धेतोः, अतः अस्मात् एव कारणात् प्राक् प्रतिपादित दिशा यतः शब्दानां गृहीतानाम् एव ज्ञान कारणत्वम्, गृहीतानां शब्दानाम् एव ज्ञान कारणत्वम् इत्यस्मात् धेतोः अनिर्ज्ञात रूपत्वात्। पुनः सः विषयः आगतः अनिर्ज्ञात रूपत्वात्। अनिर्ज्ञातः रूपं यस्य तद अनिर्ज्ञात रूपं तस्य भावः अनिर्ज्ञात रूपत्वात्, तस्मात् अनिर्ज्ञात रूपात् तस्य भावः अनिर्ज्ञात रूपत्वात् इत्यादि। तो अनिर्ज्ञात रूपत्वात् शब्दस्य यत् स्वरूपं तस्य स्वरूपस्य ज्ञानं कदा न भवति, तत्र कारणद्वयं तु पूर्वं प्रतिपादितं, पुनः एकं कारणम् उच्यते। तत्र पूर्वं कारणद्वयं किमासीत्, यत् शब्दस्य यदा अभिव्यक्तिः न जाता, अर्थात शब्दस्य अभिव्यक्तेः प्राक् अपि शब्दस्य स्वरूपं न ज्ञायते। शब्दस्य यदा वक्तुः हृदये सूक्ष्म रूपेण शब्दः विद्यते अनुच्चारित दशायां, तदानीन्तन अर्थात शब्दस्य अभिव्यक्तिर्न जाता। एवं सति शब्दस्य अभिव्यक्तेः प्राक् शब्दस्य स्वरूपं न ज्ञायते। एवमेव अभिव्यक्तिः जाता, किन्तु दूरत्व दोषादपि शब्दस्य स्वरूप ज्ञानं न भवति। यथा अहम् उक्तवान् अस्मि यत् एकः जनः प्रयागराजे वर्तते, अपरश्च जनः काश्यां वर्तते। प्रयागराजेन जनेन उच्चारितः यः शब्दः, तस्य शब्दस्य स्वरूपं काशीस्थः यः जनः तं जनं न जानाति। कारणं श्रवणेन्द्रियजन्य ज्ञान विषयो न जातः दूरत्व दोष कारणात्। तृतीयं कारणमुच्यते यद् शब्दस्य स्वरूपस्य ज्ञानं न भवति, स्पष्ट स्वरूपस्य ज्ञानं न भवति, तत्र तृतीयमपि कारणं भवति स्पष्ट उच्चारणाभावः। यदि कश्चन भग्नदन्तः विद्यते, तेन भग्नदन्तेन यदा कश्चन शब्दः उच्चार्यते, तदा अपरेण जनेन न सम्यक् तस्योच्चारणं श्रुतं। ध्वनिः स्पष्टा न जात, ध्वनिः न स्पष्टः जातः। एतस्मात् कारणात् अन्यः यः जनः श्रोतृरूपेण विद्यमानः यः जनः श्रोता यः विद्यते, सः भग्नदन्तेन उच्चारितः शब्दः या उच्चारितं शब्दं न श्रुतवान्। तदा सः पृच्छति अयं किम आह, अयं भग्नदन्तः किम आह। आह शब्दः जिज्ञासा प्रश्नपरः। आह इति शब्दः क्रियावाचकं रूपम् इति प्रश्नपरम्। जिज्ञासाजनक शब्द प्रयोगो हि प्रश्नः। तो अयं किम आह, अयं जिज्ञासाजनकः यः शब्द प्रयोगः, सः जिज्ञासाजनक शब्द प्रयोगस्य विषयः कः, किं विषयकः अयं प्रश्नः। तदा ऐकमत्येन सर्वैः उच्यते यद् शब्द विषयकः अयं प्रश्नः। भग्नदन्तेन उच्चारितः शब्दः श्रोता न सम्यक् श्रुतवान्, तदानीन्तन काले सः पृच्छति अयं किम आह। अयं किम आह, अयं अर्थात अयं भग्नदन्तः किम आह इति
तत्र अयम अयम प्रश्नः जिज्ञासाजनक शब्द प्रयोगः। तो जिज्ञासाजनक शब्द प्रयोग विषयता कुत्र अस्ति? जिज्ञासाजनक शब्द प्रयोग विषयः कः इति यदा विचार्यते तदा स्पष्टमेव प्रतिभाति यत् शब्द विषयिणी एव जिज्ञासा वर्तते। शब्द विषयकः एव जिज्ञासाजनक शब्द प्रयोगः। एवं सति किम आगतम् यद यतः शब्द ज्ञानार्थम एव पृच्छ्यते श्रोत्रा अतः एतस्मात् कारणात् इदमेव निश्चीयते यद अज्ञात शब्दानाम् अर्थज्ञान कारणत्वे प्रश्नः नोत्पद्यते। अज्ञात शब्दानाम् अर्थज्ञान कारणत्वे प्रश्नः नोत्पद्यते। चिन्तयन्तु, गभीरः विषयः। यद अन्यः कश्चन जनः पृच्छति अयं भवद्भिः यः शब्दः उच्चारितः तस्य शब्दस्य कः अर्थः? एतद् पदजन्यार्थः कः? अयमपि प्रश्नः भवति। अर्थज्ञान विषयकः प्रश्नः। शब्द ज्ञान विषयकोऽपि प्रश्नः भवति। किमाहित्यवधीयते अतो अनिर्ज्ञात रूपत्वात् किमाहित्यवधीयते इत्यनेन इदमेव प्रतिपादितं यद शब्द ज्ञान विषयकः प्रश्नः। अर्थ ज्ञान विषयकः प्रश्नः कदा भवति? यदा शब्दस्य सम्यक् स्वरूपस्य ज्ञानं भवति। शब्दस्य यत् स्वरूपं तस्य सम्यक् ज्ञानं भवति तदा एव तत् शब्दनिष्ठ या तत् तेन शब्देन जायमानः यः अर्थः तदर्थ ज्ञान विषयकः प्रश्नः जायते। यदि शब्दस्वरूपस्य ज्ञानं न भवति तदानीन्तन काले तत्शब्दजन्यः यः अर्थः तदर्थ विषयकः प्रश्नः नोत्पद्यते। शब्दज्ञानं विनैव अर्थज्ञानं शब्दज्ञानं विना अर्थज्ञानं न संभवति। इदानीम् अपरं दृष्टान्तं ददाति यत् न इन्द्रियाणां प्रकाशे अर्थे स्वरूपं गृह्यते यथा इन्द्रियाणां ज्ञानेन्द्रियाणां चक्षुरादीनां स्वरूपं भास्वर शुक्ल रूपादिकं। प्रकाशस्य स्वरूपं किं भवति? भास्वर शुक्ल रूपादिकम् इति प्रकाशस्य स्वरूपम्। भास्वर शुक्ल रूपादिकं यत् प्रकाश्यं तस्मिन् अर्थे स्वरूपं गृह्यते यथा न इंद्रियाणि। अर्थात इंद्रियाणि अज्ञातानि सन्ति। अज्ञातैः इंद्रियैः अपि घटादिकं ज्ञानं यथा भवति यथा अज्ञातैः इंद्रियैः कारणमस्ति कारणानि सन्ति इंद्रियाणि कार्यमस्ति तत्तद् इंद्रियजन्य विषय ज्ञानं कार्यमस्ति। भवतु इंद्रियाणां ज्ञानेन्द्रियाणां विषयः निर्धारितः यद अस्य इंद्रियस्य अयं विषयः अनेन इंद्रियेण अस्यैव विषयस्य ज्ञानं भविष्यति विषयान्तरस्य ज्ञानं न भवति। परञ्च यथा गृह्यते यथा इंद्रियाणि अज्ञातानि सन्ति तथापि घटादिकं ज्ञानं प्रति कारणानि भवन्ति तथा शब्दः न भवति। अज्ञातानि इंद्रियाणि अपि
यथा कारणानि तथा अज्ञातः शब्दः अर्थबोधं प्रति कारणं न भवति इति वैपरीत्ये दृष्टान्तः वर्तते। एवं रीत्या ज्ञातः एव शब्दः अर्थबोधं प्रति कारणं, अज्ञातः शब्दः अर्थबोधं प्रति न कारणं। तो यदि ज्ञातः शब्दः एव अर्थबोधं प्रति कारणं तदा सर्वप्रथमं शब्दस्य ज्ञानं भविष्यति। सर्वप्रथमं शब्दस्य ज्ञानं भवितव्यं। शब्दज्ञानानन्तरं तन्निष्ठायाः शक्तेः ज्ञानं भवितव्यं। तदनन्तरं तेन शब्देन अर्थबोधः जायते, अर्थबोधः भवति। एवं रीत्या अवश्यमेव इदं स्वीकर्तव्यं यद शब्दे ज्ञानजनकत्वं ज्ञानविषयत्वं च इति शक्तिद्वये सम्पन्नः भवति शब्दः। इदानीं अस्याः कारिकायाः अस्य पद्यस्य वा निष्कर्षरूपेण यदि वच्मि यद् किं वक्तुम् इच्छति आचार्यः भर्तृहरिः तदा इदमेव अस्याः कारिकायाः पद्यस्य वा सारांशः भवितुमर्हति यद् इन्द्रियेषु शब्देषु च ज्ञान कारणत्वं साम्यं वर्तते। इन्द्रियेषु शब्देषु च प्रमेयोपलब्धि साधनं प्रमाणम्। प्रमेयोपलब्धि साधनं यद् भवति तदेव प्रमाणम्। इन्द्रियेषु अपि प्रमेयोपलब्धि साधनत्वं विद्यते, शब्देष्वपि प्रमेयोपलब्धि साधनत्वं विद्यते। अतः इन्द्रियेषु शब्देषु च उभयोः ज्ञान कारणत्वं साम्यं वर्तते। ज्ञान कारणत्वे न कश्चन मतभेदः। भेदः अयमेव यद् इन्द्रियैः यद् ज्ञानं भवति तद् प्रत्यक्षात्मकं, किन्तु शब्देन यद् ज्ञानं भवति तत्तु अप्रत्यक्षात्मकमपि ज्ञानं भवति। शब्द प्रमाणेन यद् ज्ञानं भवति तत्तु अप्रत्यक्षात्मकमपि। यथा अस्माभिः श्रूयते यद् स्वर्गे अप्सराः अपसराणां स्वर्गनिष्ठानाम् अप्सराणां प्रत्यक्षात्मकं ज्ञानं न कर्तुं शक्नुमः। अनुमानेन वा ज्ञानं न कर्तुं शक्नुमः। यतोहि तत्र अनुमानं तु भवितुमर्हत्येव नहि, व्याप्तिज्ञानमेव न जातम्। उपमान प्रमाणेनापि स्वर्गनिष्ठानाम् अप्सराणां ज्ञानं न भवितुमर्हति। यतोहि उपमानस्थलेपि एकस्य प्रत्यक्षात्मकं ज्ञानं भवति, किन्तु अपरः पदार्थः पूर्वं न ज्ञातो भवति। तत्सादृश्यात् तत्पदनिष्ठा शक्ति ज्ञानं तत्पदार्थस्य ज्ञानम्। एवं सति प्रत्यक्ष प्रमाणेन, अनुमान प्रमाणेन, शब्द प्रमाणेन वा स्वर्गे अप्सराः स्वर्गनिष्ठानाम् अप्सराणां ज्ञानं न भवितुमर्हति। अतः तस्य ज्ञानं शब्द प्रमाणेनैव जायते। एवं रीत्या प्रमेयोपलब्धि साधनत्वं यथा इंद्रियेषु तथा शब्देषु समान रूपेण वर्तते, किंतु भेदः वर्तते उभयोर्मध्ये। अयमेव उभयोर्मध्ये भेदः यद् इंद्रियाणि अज्ञातानि सन्ति, प्रमेयोपलब्धि साधनत्वम् इंद्रियेषु वर्तते, किंतु यत्र प्रमेयोपलब्धि साधनत्वम् अस्ति
तानि अज्ञातानि सन्ति। शब्दे प्रमेयोपलब्धि साधनत्वं विद्यते, किंतु ज्ञातः शब्दः एव प्रमेयोपलब्धि साधनं भवति। अज्ञातः शब्दः कदापि प्रमेयोपलब्धि साधनं न भवति। इति तयोर्मध्ये वैषम्यं, तयोर्मध्ये भेदः, इंद्रिय शब्दयोर्मध्ये अयं भेदः। प्रमेयोपलब्धि साधनत्वं समानत्वेपि ज्ञान कारणत्वस्य समानत्वेपि इंद्रिय शब्दयोर्मध्ये अयं भेदः वर्तते। शब्दानां स्वरूपे अज्ञाते सति प्रतिपत्तुः अर्थज्ञानस्य उपपत्तिर्न भवति। शब्द विषयकः तदानीन्तन काले शब्द विषयकः एव प्रश्नः उपपद्यते, उपलभ्यते। इंद्रियाणां स्वरूपे अज्ञाते अर्थज्ञाने न काचित् प्रतिबंधकता भवति। अर्थज्ञाने न कश्चनपि प्रतिबंधकः, अपितु अज्ञातैः एव इंद्रियैः सर्वदा अर्थज्ञान दर्शनात् इंद्रिय जिज्ञासया प्रश्नः नोपलभ्यते। कदापि एवं न भवति यद् इंद्रियमस्ति न वा, इंद्रियमस्ति न वा इति प्रश्नः न भवति। किन्तु यदि शब्दस्वरूपस्य ज्ञानं न भवति चेत् तदा अवश्यमेव अयं प्रश्नः भवति यद् अनेन जनेन किमुच्यते इति। एवं सति शब्दैः अर्थज्ञाने शब्दज्ञानस्य, शब्दैः अर्थज्ञाने शब्दज्ञानस्य अपेक्षता वर्तते। अर्थज्ञानं शब्दज्ञान सापेक्षमस्ति। अज्ञाते शब्दे तस्य ज्ञानाय प्रश्नः नोपपद्यते। एवं सति अवश्यमेव स्वीकर्तव्यं यद् इंद्रियेषु इंद्रियाणां विषये प्रश्नः नोत्पद्यते यद् इंद्रियाणां सत्तास्ति न वा, किन्तु यदि शब्दस्वरूपस्य ज्ञानं भवति, इंद्रिय स्वरूप ज्ञानाय यथा प्रश्नः नोपपद्यते तथा शब्द विषये नास्ति। यदि केनचिदपि कारणेन दूरत्व दोषवशात् उच्चारणे स्पष्टत्वाभावात्, उच्चारणे स्पष्टतायाः अभावात्, अनभिव्यक्ति कारणाद् वा यदि शब्दस्वरूपस्य ज्ञानं न भवति चेत् तदा सर्वप्रथमं शब्दस्वरूप विषयकः एव प्रश्नः लोके उपपद्यते। एवं रीत्या अवश्यमेव इदं स्वीकर्तव्यं यद् प्रथमं शब्दस्य ज्ञानं, शब्दज्ञानानन्तरमेव तन्निष्ठायाः शक्तेः स्मरणं, पदार्थोपस्थितिः, पदनिष्ठ शक्ति निरूपकत्वं। पदार्थत्वं किमस्ति? पदनिष्ठ शक्ति निरूपकत्वं। यत्र पदनिष्ठ शक्ति निरूपकत्वं विद्यते तत्रैव पदार्थत्वमपि। तो ये पदनिष्ठ शक्ति निरूपकत्वमेव पदार्थत्वं, तत्र यदि पदस्यैव ज्ञानं न भविष्यति तदा तन्निष्ठ शक्ति निरूपकत्वस्य ज्ञानं कथं भवितुमर्हति? पदनिष्ठ शक्ति निरूपकत्वं पदार्थत्वमिति मते पदार्थत्वस्य आश्रयः, पदार्थत्वस्य आश्रयः विद्यते पदम्, शक्तेः आश्रयः विद्यते पदम्। यदि पदस्यैव ज्ञानं न भविष्यति चेत् आश्रयसिद्धिः, आश्रयस्य सिद्धत्वात् कदापि अर्थस्य अनुमानम्, अर्थस्य ज्ञानं वा न भवितुमर्हति। अतः पदनिष्ठ शक्ति निरूपकत्वं
पदार्थत्वमिति पदनिष्ठ शक्ति निरूपकत्वं पदार्थत्वमिति मतेपि पदार्थ ज्ञानाय पूर्वं पद ज्ञानम आवश्यकम। पद ज्ञानम शब्द स्वरूपम, तो पूर्वं शब्दस्य स्वरूप ज्ञानम आवश्यकम। शब्द स्वरूप ज्ञानानन्तरमेव अर्थस्य ज्ञानं भवति, शक्तेः ज्ञानं भवति, स्मरणं वा भवति। तदनन्तरं तेन शब्देन अर्थः उपपद्यते। एवं रीत्या सिद्ध्यति यत् ज्ञातः शब्दः एव अर्थबोधकः, अज्ञातः शब्दः अर्थबोधकः न भवति। एवं रीत्या शब्दे ज्ञानजनकत्वमपि शब्दे ज्ञान विषयत्वमपि अर्थात ग्राह्यत्वं ग्राहकत्वम् इति शक्तिद्वय संपन्नं भवति पदम्। ग्राह्यत्वं ग्राहकत्वमिति शक्तिद्वय संपन्नं भवति पदमिति। इदमेव तात्पर्यं विद्यते अस्याः कारिकायाः। अद्य कारिकाद्वयस्य व्याख्यानं जातम्। पुनः श्वः भगवत्कृपया स्वसमये उपस्थितो भविष्यामि। एतदनन्तरं किन्तु एतत् प्राक् पुनः एकं वाक्यं कथयामि, सूचनाञ्च कथयामि। संयोजक महोदयाः भवन्तः शृण्वन्तु। गत सप्ताहे रविवासरे एन कारणेन पाठः न जातः, व्यवधानं जातम्। यदि तत् कारणं पुनः आगमिष्यति चेत् अहं भवतां गणे पाठं नैव पाठयिष्यामि। स्व फेसबुक गणमाध्यमेनैव अहं वाक्यपदीयस्य व्याख्यानस्य सम्पूर्तिं करिष्यामि। यतोहि बहुधा मया उक्तम्। साक्षात् प्रसारणस्य येन माध्यमेन साक्षात् प्रसारणं भवति। यदि तस्य विधानं भवति चेत् लाइव आन न भवति चेत् प्रसारणं न भवति। इति भवतामिदं कर्तव्यं यद् 5 वादने अहं पाठयामि, तत्र भवतामिदं कर्तव्यं यद् लाइव आन भवेत्। अहं दूरभाषमाध्यमेन नैव सूचयामि, नैव सूचनां दास्यामि यद् भवन्तः लाइव आन करोतु इति भवतां कर्तव्यं यद् तस्य उद्घाटनं स्यात्। गत सप्ताहे इदमेव जातम्। ततः पूर्वं नैकवारं दूरभाष माध्यमेन संपर्कः साधितः मया। इदं न समीचीनम्। अतः पुनः यदि पुनः अस्य असावधान पुनः यदि एवं भूतं भविष्यति चेत्, त्रुटेः पुनरागमनं भविष्यति चेत् तदा अहं भवतां गणे नैव पाठयिष्यामि इति सूचना। अतः पुनः अहं दूरभाषमाध्यमेन सूचनां भवतां नैव दास्यामि यद् भवन्तः लाइव आन कुर्वन्तु, नैव दास्यामि। अहम् अवशिष्टाः याः कारिकाः सन्ति वाक्यपदीयस्य ब्रह्मकाण्डस्य, तासां कारिकाणां व्याख्यानं स्वफेसबुक माध्यमेन सम्पूर्णं करिष्यामि। अतः अवश्यमेव ध्यानेन श्रोतव्यं राजकुमार मिश्र महोदयाः। पुनः तस्याः त्रुटेः आगमनं न भवितव्यम्। धन्यवादाः। नमो नमः। समेषां कृते।